अथ वारिणि घोरतरं फणिनं प्रतिवारयितुं कृतधिर्भगवन् द्रुतमारिथ तीरगनीपतरुं विषमारुतशोषितपर्णजयम् अधिरुह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोज्ञरुचा ह्रदवारिणि दूरतरं न्यपतः परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतो गुरुभारविकम्पि विजृम्भिजला परिमज्जयति स्म धनुःशतकं तटिनी झटिति स्फुटघोषवती अथ दिक्षु विदिक्षु परिक्षुभित भ्रमितोदरवारि निनादभरैः उदगादुदगादुरगाधिपतिस्त्वदुपान्तमशान्तरुषान्धमनाः फणशृङ्गसहस्रविनिस्रमरज्ज्वलदग्निकणोग्रविषाम्बुधरं पुरतः फणिनं समलोकयथ बहुशृङ्गिणमञ्जनशैलमिव ज्वलदक्षिपरिक्षरदुग्रविषश्वसनोष्मभर समहाभुजग परिदश्य भवन्तमनन्दबलं समावेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलिते तटगामिनि बालकधेनुगणे व्रजगे गतलेऽप्यनिमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशामवलोक्य जिहासुषु जीवभरं फणिबन्धनमाशु विमुच्य जवादुदगम्यतहासजुषा भवता अधिरुह्य तत फणिराजफणान् ननृदे भवता मृदुपादरुचा कलशिञ्जितनूपुरमञ्जुमिळल् करकङ्कणसङ्कुलसङ्कुणितम् जहृषु पशुपास्तुतुषुर्मुनयो ववृषुः कुसुमानि सुरेन्द्रगणा त्वयि नृत्यति मारुतगेगपते परिपाहि समां त्वमदान्तगदाल्।